गत्य अस्मान् सर्वानपि स्वीय उद्बोधनेन कृपया उपकुर्वन्तु। माननीयाः प्रोफेसर श्री प्रभाकुमार महोदयाः। ॐ इडा सरस्वती मही तिस्रो देवीर्मयो भुवः बर्हि सीदन्तु वस्रिधः। ॐ शान्तिः शान्तिः शान्तिः। नमः सदसे सदसस्पतये च। अद्यास्मिन् उत्कर्षमहोत्सवे समागतायाः मे मोमुद्यते चेतः तदर्थं केन्द्रीय संस्कृत विश्वविद्यालय देहल्याः कुलपति महोदयेभ्यः, स्नेहास्पदेभ्यः श्रीनिवास वरखेड़ी महोदयेभ्यः, श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विश्वविद्यालयस्य कुलपतिवर्येभ्यः, मुरली मनोहर पाठकेभ्यः, अपि च तिरुपतिस्थ राष्ट्रीय संस्कृत विश्वविद्यालयस्य कुलपति महाशयेभ्यः प्रोफेसर राधाकांत ठाकुर वर्येभ्यः प्रभूतान् धन्यवादान् व्याहरामि। यैः अस्याः कार्यक्रमस्य सम्भूय संकल्पना कृता अपि च मह्यं निमन्त्रणं प्रेषितम्। अहम् आत्मानं सौभाग्यशालिनीं मन्ये यदस्मिन् सत्रे सभाध्यक्षरूपेण अत्र विराजमानाः सन्ति भारतीय विद्या विशारदाः प्रोफेसर राधावल्लभ त्रिपाठी वर्याः, स्नेहास्पदाः विशिष्टातिथयः प्रोफेसर दीप्ति त्रिपाठी महाभागाः, संचालक महाशयाः प्रोफेसर पवन कुमार महोदयाः, उद्बोधिका वर्याः उमा रानी त्रिपाठी महोदयाः, अभिरूप भूयिष्ठाः पारिषद्याश्च। भारतीय विद्यानां पाश्चात्य विमर्शः इत्यमुं विषयमधिकृत्य संबोधनाय आदिष्टा अस्मि। तत्र भारतीय विद्याः अनन्ताः सन्तीति सुविदितमेवात्र भवतां समेषाम्। उपनिषत्सु बह्व्यः विद्याः निर्दिष्टाः सन्ति। तत्र 14 विद्यास्थानरूपेण 14 विद्यानां निर्देशो विधीयते। परं तत्रापि यदि वेदादेव प्रारभ्यते तर्हि अनन्ता वै वेदाः इति सुविदितमेव समेषाम्। वेदा हि एतासां भारतीय विद्यानाम् उत्सभूता इति कृत्वा वेदविषये तावत् पाश्चात्य विदुषां बहुविधो विमर्शः गतेषु शताब्दत्रयेषु परिलक्ष्यते, यस्य दिग्दर्शनं भारतीयैर्विद्वद्भिः नैकधा विहितं प्रकाशितं च। मयापि तत्र शर्मण्यदेशे वेदाध्ययनम् अवलम्ब्य शोधपत्रमेकं लिखितमस्ति, यत् खलु भण्डारकर प्राच्यविद्याशोधसंस्थानपत्रिकायां पूर्वप्रकाशितम्। अपरं च विपुलं वैदिकवाङ्मयम् उपलक्ष्य वैदिकदर्शनं चाधृत्य पाश्चात्यैर्विद्वद्भिः कृतभूरि परिश्रमैः ये शोधग्रन्थाः लेखाः वा लिखिताः सन्ति तेषां सर्वेषाम् एकत्र संकलनम् आकलनं च कर्तुम् अहम् अस्मिन् सीमितसमये नैव पारयामि। केवलम् एतन्निवेदयामि यदहं सामान्यतः भारतीयदर्शनस्य तत्रापि च विशिष्य वैशेषिकदर्शनस्य विद्यार्थिनी वर्ते, तद्विषये च पाश्चात्यविमर्शो मया एकस्मिन् स्वीये ग्रन्थे विश्वस्मिन् जगति ये विद्वांसः वैशेषिकदर्शनमधिकृत्य कार्यं कुर्वन्ति तेषां विवरणमपि सविस्तरं प्रदत्तमस्ति, पूर्वप्रकाशितं चापि विद्यते। एवमेव शर्मण्यदेशे संस्कृताध्ययनविषयेपि पूर्वं लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विद्यापीठेन प्रकाशिते ग्रन्थे एकस्मिन् संस्कृत स्टडीज अब्रॉड इति शीर्षके पूर्वमेव स लेखः मम प्रकाशितः अस्ति। अतः एतद्विषये अहं पुनः पिष्टपेषणं न करोमि। अस्तु,
अद्य अस्मिन् कार्यक्रमे हम भारतीयविद्यानां विषये कैश्चित् पाश्चात्यैर्विद्वद्भिः प्रकटीकृतैः उत्कर्षपरिचायकैर्वचोभिरेकं स्तवकं रचयित्वा स्थालीपुलाकन्यायेन निदर्शयितुं कामा अस्मि। तत्र यदि पाश्चात्यानां विमर्शविषये चर्चा क्रियेत तर्हि चतुर्विधः विमर्शः दृष्टिपथम् आयाति। प्रथमं तावत् संकलनं संपादनं वा, सामग्री संकलनं ग्रंथ संपादनं वा। द्वितीयं सूचीकरणं वर्गीकरणं वा। तृतीयः अनुवादः भाषान्तरणं वा। चतुर्थः समालोचनं विमर्शः वा। अतः प्रथमं तावदहं वेदविद्या, उपनिषद, अध्यात्मविद्या, वेदान्तविद्या, भगवद्गीता, योगविद्या, तत्वविद्या, पदार्थविद्या, प्रमाणविद्या, बौद्धविद्या, जैनविद्या, संस्कृतविद्या च एतासां विद्यानां विषये पाश्चात्यैर्विद्वद्भिः अभिव्यक्तविचारान् संकेतरूपेण अत्र प्रस्तोतुं कामा अस्मि। तेषां विचारान् अहम् आङ्ग्लभाषया एव प्रस्तौमि, यतोहि अनुवादकार्यस्य समयः नासीत्, परम् अपरस्मिन् काले अनुवादं कृत्वा एव प्रकाशनार्थं दास्यामीति। वेदविद्या, तत्र एकः फ्रान्स् देशीयः विद्वान् ज्यान् ले मी सः कथयति, द वेदा itself is the secret of Veda, the foundation stone that India contributed to civilization. The Veda is said to embody the regulations, the laws of the universe as seen by gifted poets, prophets or seers, the rishis, set by them in a special language to be joyfully proclaimed for future ages. It has come down to us through an elaborate tradition consciously designed to prevent any distortion. Next is Ralph Waldo Emerson. The Vedas haunt me. In them I have found eternal compensation, unfathomable power and unbroken peace. R.W. Emerson, अमेरिका देशीयः विद्वान्। तर्हि फ्रांसिस वोल्टेयर, फ्रांस देशीयः विद्वान् कथयति, द वेदा वाज द मोस्ट प्रेशियस गिफ्ट फॉर विच द वेस्ट हैड एवर बीन इंडेटेड टू द ईस्ट। हेनरी डेविड थरो, one sentence of Vedas is worth the state of Massachusetts many times over. अमेरिका देशीयः। तदनु उपनिषदः अध्यात्मविद्या वा। तस्मिन् विषये शोपेन्हार् महोदयस्य नाम सर्वेपि जानन्ति। तेषामिदं कथनं सुप्रथितमेव। In the whole world there is no study so beneficial and so elevating as that of the Upanishads. It has been the solace of my life and it will be the solace of my death. They are the product of the highest wisdom. German देशीयः। तदनु एर्विन् श्रोडिङ्गर्, शर्मण्यदेशीयः अयमपि शोपेन्हार् महोदयस्य शिष्यः एकः वैज्ञानिकः अस्ति श्रोडिङ्गर्। In all world there is no kind of framework within which we can find consciousness in the plural. This is simply something we construct because of the temporal plurality of individuals. But it is a अयं ग्रन्थः हाल्बफास् महोदयस्य एकः अत्यन्त उत्कृष्टः ग्रन्थः वर्तते, येन पाश्चात्यदेशेषु वैशेषिकशास्त्रं प्रति उद्बुद्धः। तदनु अमेरिका देशीयः कार्ल एच पॉटर महाभागः, वयं सर्वे जानीमः तस्य योगदानम्। एन्साइक्लोपीडिया ऑफ इंडियन फिलॉसफीज वॉल्यूम्स 1 to 25 अनेन सम्पादितः अयं विश्वकोशः अस्मै अपि भारतदेशेन 1920 वर्षे पद्मश्री उपाधिः प्रदत्तः आसीत्। तर्हि अमेरिका देशीयः अन्यः एकः विद्वान् M.B. एमिनो महोदयः
वेताल पञ्चविंशतिकाम् अधिकृत्य शोधकार्यं कृतवान्। अयं महाशयः अमेरिकन् ओरियेण्टल् सोसैटी संस्थायाः अध्यक्षः आसीत्। अनेन एका महती समासतः एतदेवास्ति मे निवेदनं यत् भारतीयविद्यानां विषये पाश्चात्यैर्विद्वद्भिः यः विपुलः विमर्शो विहितः तस्य सकलस्य समेकितस्य एकत्र परिचयः यदि क्रियेत तर्हि विद्यार्थिनां कृते शोधार्थिनां कृते च महान् उपकारो भूयादिति। यथा कार्ल पॉटर महोदयेन भारतीयदर्शनविषये कृतकार्याणां समेषां विदुषां परिचयः प्रदत्तः, परं तेन केवलम् आङ्ग्लभाषायाम् अथवा अन्यस्यां कस्यामपि यूरोपीयभाषायां कृतानां ग्रन्थानाम् एव चर्चा स्वस्मिन् विश्वकोशे कृता। तत्र हिंदी, भारतीयभाषाः, संस्कृतभाषया या ये अपि केऽपि शोधकार्य ग्रन्थाः प्रकाशिताः तेषां सूची तत्र नास्ति। एवमेव अन्यासामपि विद्यानां विषये अस्माभिः प्रयासः करणीयः। तत्र नव्यन्यायविषये H.H. इंगल्स् महोदयेन मेटीरियल्स् फॉर द स्टडी ऑफ नव्यन्याय लॉजिक संकलितः। तथैव शर्मण्यदेशे हाम्बुर्ग् विश्वविद्यालये आचार्यरूपेण प्रतिष्ठितैः बौद्धविद्याविशेषज्ञैः प्रोफेसर हारुनागा इज़ाक्सन् महोदयैः मेटीरियल्स् फॉर द स्टडी ऑफ वैशेषिक इति विषयम् अधिकृत्य शोधकार्यं कृतम्। इतोपि अधिकं बहवः विद्वांसः विदुष्यः वा सन्ति स्युर्वा येषां कार्यं मया नात्र संकेतयितुं शक्यते, परं सर्वेभ्यः तेभ्यः कृतकार्येभ्यः प्रणतिततिं विनिवेदयामि। अपि च अत्र समुपस्थितेभ्यः अत्र भवद्भ्यः सर्वेभ्यः प्रणामाञ्जलिं समर्प्य विरमामि। एतदेव मम निवेदनं यदस्मिन् विषये अस्माभिः विशेषतः विश्वविद्यालयैः त्रिभिः विश्वविद्यालयैः अस्मिन् विषये एका परियोजना प्रारब्धव्या, यत्र समेषां पाश्चात्यविदुषां प्रयासानां सूची अथवा तेषां संकलनम् आकलनं च क्रियेत इत्येव मे अभ्यर्थना इत्युक्त्वा विरमामि। सूत्ररूपेण निदर्शनरूपेण इव एतत् मया प्रतिपादितं। धन्यवादाः।